वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरणसिद्धान्तलघुमञ्जूषायां निपातार्थप्रकरणे नयर्थविचारे पञ्चमम् अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति। प्रथमः अंशः अत्यन्ताभावार्थक नयः क्रियायामेव अन्वये एक एव नै भवतु तेनैव बोधसंभवे बहूनां नयां प्रयोगः व्यर्थः किल इति विचारः। द्वितीयः अंशः मैत्रस्य इदं न चैत्रस्य। अत्र षष्ठ्याः स्वत्ववान् अर्थः। नयर्थे भेदे षष्ठ्यर्थस्य अन्वयः नै चैत्र स्वत्ववद्भिन्नम् इति बोधः जायते इति मतविचारः। तृतीयः अंशः अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वञ्च अभावे व्युत्पत्तिबललभ्यम् इति यत् वर्तते वचनं तत् भाष्यारूढम् इति प्रतिपादनं। चतुर्थः अंशः अन्वयितावच्छेदकशब्देन नयर्थान्वयी विशेषणमुच्यते इति प्रतिपादनं। ततः घटत्वादेः अवच्छेदकत्वे व्यक्तिविशेषबोधः कथम् इति विचारः। तदुत्तरं घटाभावो नास्ति इत्यस्य घटाभावकर्तृकसत्ताभावः इत्यर्थः। अन्तिमः अंशः आरोपस्य अभावधीहेतुत्वं भाष्यसम्मतम् इति प्रतिपादनम्। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः अत्यन्ताभावार्थकनयः क्रियायामेव अन्वयस्वीकारे न क्रोधः न च मात्सर्यम् इत्यादौ बहूनां नयां प्रयोगः व्यर्थः किल इति आक्षेपः। तस्य समाधानं मैत्रस्येदं न चैत्रस्य। अत्र दीधितिकारैः यः बोधः उपवर्णितः तत्र विचारः। यन्निरूपिते अथवा यन्निष्ठे अर्थे या विभक्तिः तदर्थस्य तेनैव तत्रैव अन्वयौचित्यम् इति प्रतिपादनम्। अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वञ्च अभावे व्युत्पत्तिबललभ्यम् इति शिरोमणिवचनं यद्वर्तते तत् अस्माकम् अनुकूलं भाष्यानुकूलम् इति प्रतिपादनम्। अन्वयितावच्छेदकेति व्युत्पत्तिबललभ्यम् इति स्वीकारे पीतघटत्वावच्छिन्नाभावबोधः न संभवति। कुतः? तत्रापि घटत्वस्य अवच्छेदकत्वात् इति विचारः। विशिष्टबोधे विशेष्यवृत्तिधर्मस्यैव प्रतियोगितावच्छेदकत्वम्। अन्वयितावच्छेदकं घटो नास्ति इत्यादौ घटत्वादिकं। नेलघटो नास्ति तत्र नेलत्वादिकम् अन्वयितावच्छेदकम्। अभावस्य भावप्रतियोगिकत्वमेव अभावाभावः इति व्यवहारः अप्रामाणिकः। प्रतियोग्यारोपः अभावज्ञाने तद्व्यवहारे च हेतुः। आरोपस्य अभावधीहेतुत्वे भाष्यं प्रमाणत्वेन प्रदर्श्यते। असमस्थस्थले नयः अभावः अर्थः इत्युक्तं। तत्र नयर्थः द्विधा दृश्यते। एकः अत्यन्ताभावः, अन्यः भेदः। अत्यन्ताभावार्थकनयः अर्थात् प्रसज्यप्रतिषेधस्थले क्रियायाम् अन्वयः इत्युक्तं। यदि क्रियायाम् अन्वयः तर्हि दोषः वर्तते किल इति शङ्का क्रियते। कुत्र? न क्रोधः न च मात्सर्यं न लोभः नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। तत्र नयर्थात्यन्ताभावस्य क्रियायाम् अन्वयनियमात् एकेन नया तदभावबोधः संभवति। अनेकनयां प्रयोगः किमर्थः इति आक्षेपः। किञ्च तत्र भवन्ति इति बहुवचनान्तप्रयोगः वर्तते। क्रोधः मात्सर्यम् एकवचनान्तप्रयोगः वर्तते। कथं समन्वयः?
कुतः वचनभेदः वर्तते किल इति चेत् तस्य समाधानमुच्यते प्रत्येकं क्रोधादिभवनाभावबोधनाय अनेकनयां प्रयोगः समुदितानां क्रोधादिभवनानाम् अभावबोधनाय भवन्ति इति बहुवचनप्रयोगः एवं रीत्या दोषद्वयं परिह्रियते पुनः शङ्का क्रियते क्रोधः इति एकवचनान्तं तत्र एकवचनान्तत्वेन कथम् अन्वयः भवन्ति इत्यनेन इति शङ्का जायते तस्य समाधानमुच्यते पूर्वार्थे एकवचनान्ताः शब्दाः वर्तन्ते अतः प्रत्येकं भवति क्रोधः भवति मात्सर्यं भवति इति द्वितीयपादे भवन्ति इति बहुवचनान्तप्रयोगः वर्तते तत्र एते इति बहुवचनान्तस्य अध्याहारः क्रियते न तं विरिञ्च्यो न भावो न लक्ष्मीः न धनाधिपः दातुमर्हन्ति विभवं विष्णोराराधनेन यः अत्रापि बहवः नयः वर्तन्ते पूर्ववत् अत्रापि समन्वयः कर्तव्यः समुदितानां बलवत्वेपि दानयोग्यत्वाभाव प्रतिपादनाय अर्हन्ति बहुवचन प्रयोगः समुदितानाम् ऐकमत्याभावेन अदातृत्वेपि प्रत्येकं दातृत्वाभाव बोधनाय नयः अनेकत्वञ्च एवञ्च एवं रीत्या अत्र दोषः नास्ति मैत्रस्य इदं न चैत्रस्य तत्र असमस्तनयः नामार्थेन अन्वयः इत्युक्तम् अन्वये आरोपितत्वं नयाद्योच्यते इति सिद्धान्तितं भवतु तत्र बोधः कथं जायते आरोपित चैत्रस्वामिकत्ववदिदं मैत्रसम्बन्धी मैत्रस्य इति वर्तते किल आरोपित चैत्रस्वामिकत्ववदिदं मैत्रसम्बन्धी आरोपितत्वं नयाद्योच्यते इति एवं स्थिते नयर्थवादे शिरोमणिकारैः किमुक्तं मैत्रस्य इदं न चैत्रस्य इति स्थले एवं रीत्या बोधं वर्णयन्ति कथं चैत्रस्य षष्ट्यन्तं पदं षष्ट्याः स्वत्ववान् अर्थः भेदः नयर्थः तन्मते तत्र षष्ट्यन्तर्धस्य अन्वयः चैत्र स्वत्ववद्भिन्नं मैत्रसम्बन्धी इति बोधः जायते इति शिरोमणिकाराः उपवर्णयन्ति तत्तु न युक्तम् इति मञ्जूषाकारः तन्निराकरोति कथं यन्निरूपिते इत्यादिना ग्रन्थसन्दर्भेण यन्निरूपिते अर्थात् चैत्रस्य इदं धनम् इत्यत्र चैत्रनिरूपितं यत् धनं तन्निष्ठे स्वत्वसम्बन्धे षष्ठी अयमेकः पक्षः अथवा यन्निष्ठे अर्धे चैत्रनिष्ठे स्वामित्वरूपे अर्धे या षष्ठी विभक्तिः स्वत्वसम्बन्धे अथवा स्वामित्वरूपे अर्धे या षष्ठी विभक्तिः तदर्थस्य नाम विभक्त्यर्थस्य तेनैव अन्वयः आद्यपक्षे चैत्रनिरूपितं यत् नाम धनं तेन अन्वयः द्वितीयपक्षे चैत्रेण चैत्ररूपे अर्धे अन्वयः उचितः अतः विभक्त्यर्थस्य प्रतियोगितया नयर्धे अन्वयः नोचितः यदि विभक्त्यर्थस्य प्रतियोगितया नयर्धे अन्वयः इत्युच्यते तर्हि तिङर्थसंख्यायाः नयर्धान्वयसम्भवात् एकत्वाभाववन्तौ पाककर्तारौ चैत्रौ उभौ चैत्रौ इत्यर्थे न पचति चैत्रौ इति प्रयोगः आपद्येत कथं एकोनद्वौ इतिवत् अत्रापि तादृशप्रयोगापत्तिः किञ्च चैत्रस्य तत्र सम्बन्धसामान्ये षष्ठी चैत्रसम्बन्धी कः
इति सम्बन्ध्यन्तर आकाङ्क्षा वर्तते, धनाद्याकाङ्क्षा वर्तते। अनयोः सम्बन्धः कः इति सम्बन्धविशेषाकाङ्क्षा वर्तते। एवं रीत्या नियमतः आकाङ्क्षायाः सत्त्वेन चैत्रधनयोः सम्बन्धं विना नैर्धस्य प्रतियोग्याकाङ्क्षया स्वत्वादिरूपः प्रतियोगिसम्बन्धः वक्तुं नैव शक्यते। स्वार्थे परिपूर्णयोरेव चैत्रस्य धनम् इत्यनयोः नैर्धसाकाङ्क्षत्वात् स्वाकाङ्क्षानिवृत्त्युत्तरमेव अन्याकाङ्क्षापूरणस्य औचित्यात् प्रतियोगितया अन्वयः वक्तुं नैव शक्यते। यन्निरूपिते यन्निष्ठेव या विभक्तिः तदर्थस्य तेनैव इति एकस्मिन् पक्षे, तत्रैव इति पक्षान्तरे अन्वय औचित्यमिति नियमः पूर्वम् उपपादितः। तादृशनियमसत्त्वेन कृतिः आख्यातार्थः अथवा फलमात्रं धात्वर्थः इति नैयायिकमतं वा अथवा मण्डनमिश्रमतं वा न युज्यते। न पचति इत्यतः कृत्यभावबोध अनापत्तिः। कुतः? चैत्रादिनिष्ठयत्ने तिङ्विधानेन यत्नस्य चैत्रादौ अन्वयानापत्तिः। प्रथमान्तार्धनिष्ठस्य यत्नस्य प्रथमान्तार्थः चैत्रः, तन्निष्ठः यत्नः, सः प्रत्ययार्थः। तस्य प्रत्ययार्थत्वेन तस्य तेनैव अन्वयौचित्येन कृत्यभावबोध अनापत्तिः न पचति इति वाक्यात्। अत्र शङ्का जायते, यत्किञ्चित् घटवति घटो नास्ति इति, अथवा यत्किञ्चित् घटे वा घटो न इति धीः घटान्तरस्य संसर्गाभावम् अन्योन्याभावं वा अवलम्ब्य कुतो न भवति? एवमेव नीलघटवति पीतघटाभावः वर्तते, अतः घटो नास्ति इति प्रयोगापत्तिः किल इति आक्षेपे स च आक्षेपः नैर्धवादे एवं रीत्या परिहृतः। कथं परिहृतः? अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वञ्च अभावे व्युत्पत्तिबललभ्यम् इति येन रूपेण प्रतियोगिनः अभावांशे विशेषणता तद्धर्मपर्याप्त प्रतियोगितावच्छेदकताकत्वम् इति तस्यार्थः। यथा घटो नास्ति, तत्र केन रूपेण प्रतियोगिनः घटत्वेन रूपेण प्रतियोगिनः घटस्य अभावांशे विशेषणत्वम्। अतः घटत्वावच्छिन्न प्रतियोगित्व संबंधेन घटस्य अभावांशे विशेषणत्वात् घटत्वावच्छिन्न प्रतियोगित्व संबंधेन घटस्य नयर्थे अभावे अन्वयः। तत्र घटत्वावच्छिन्न प्रतियोगिता कः अभावः भवति। नीलघटाभावस्य प्रतियोगिता नीलघटत्वावच्छिन्ना, किं शुद्धघटत्वावच्छिन्ना इति वक्तुं न शक्यते। अतः नीलघटाभाववति घटो नास्ति इति तत्र बोधः अथवा ज्ञानं न भवति। व्युत्पत्तिबललभ्यम् इत्युक्तं किल पूर्वं, तस्य को वार्थः? अपदार्थापि तद्रूपावच्छिन्नोपस्थापक शब्द विशेष समभिव्याहार रूप आकांक्षा बलात्, व्युत्पत्तिः नाम एतादृशी आकांक्षा, तद्बलात् प्रतियोगी संसर्गतया लभ्यं व्युत्पत्तिबललभ्यम् इत्यस्य अयमर्थः। पदान्तर असमभिव्याहारस्थले अन्वयः अयमेकः, पदान्तर समभिव्याहारस्थले अयम् अपरः। इदानीं समन्वयः कुत्र? पदान्तर समभिव्याहारस्थले। नीलघटो नास्ति, नीलपद समभिव्याहृत स्थलम् एतत्। नीलघटो नास्ति, अत्र नीलघटत्वावच्छिन्न प्रतियोगिताकत्वमेव अभावे सम्बन्धः। नीलघटवति अत्र घटो नास्ति इति व्यवहारः न भवति। कः भवति? पीतघटो नास्ति इति व्यवहारः तत्र भवत्येव।
అన్వయితావచ్ఛేదకావచ్ఛిన్న ప్రతియోగితాకత్వం అభావే వ్యుత్పత్తి బలలభ్యం ఇది రఘునాథ శిరోమణిభిః యదుక్తం తత్ భాష్యానుకూలం తత్ వైయాకరణైః స్వీక్రియతే ఇది మంజూషాకారः ప్రతిపాదయతి. కథం ధ్వనితం చేదం విరామోవసానం ఇది సూత్రే భాష్యే ఇది మంజూషాకృతా ఉక్తం. కథం అయం ధ్వనితః ఇత్యుక్తౌ తత్సూత్రే భాష్యే అభావోవసానం ఇది ఏకం లక్షణం, విరామోవసానం ఇది అన్యత్ లక్షణం. లక్షణద్వయే కస్య ధ్యాయస్త్వం ఇత్యర్థ విచారావసరే భావభావిత్వాత్ అవిరామభావిత్వాచ్చ శబ్దస్య అవసాన లక్షణం నోపపద్యతే ఇది పక్షద్వయేపి దోషః శంకితః. వర్ణానాం అభావః ఇత్యుక్తే को वार्थः वर्णत्वावच्छिन्न प्रतियोगिताकः अभावः अर्थात प्रतियोगितावच्छेदकं वर्णत्वम् इति. यदि वर्णः यः कोऽपि वर्तते तर्हि वर्णः नास्ति इति तत्र व्यवहारः न भवति इति. सामान्य धर्मावच्छिन्न प्रतियोगिताक अभाव स्वीकारादेव वायौ रूपन्नास्ति इति प्रतीत्या रूपत्वावच्छिन्न प्रतियोगिताक सामान्याभाव सिद्धिः. मणिकृतापि वायौ रूपन्नास्ति इति प्रतीत्या सामान्य धर्मावच्छिन्न प्रतियोगिताकः अभावः साधितः मणिकारैः. एवञ्च अनेन विशेषाभावकूटमेव सामान्याभावः इति मतं निरस्तम्. अत्र शङ्का क्रियते अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वस्यैव अभावे व्युत्पत्तिलभ्यत्वे पीतघटत्वावच्छिन्नाभावबोधः न संभवति. कुतः तत्रापि घटत्वस्यैव अवच्छेदकत्वं किल इति चेत् तत्र समाधानमुच्यते. अन्वयितावच्छेदकशब्देन नयर्थान्वयि विशेषणमुच्यते. यथा पीतघटो नास्ति तत्र नयर्थान्वयी घटः तद्विशेषणं पीतत्वादि. पीतघटत्वं तु न अन्वयितावच्छेदकं. कुतः? गुरुत्वात्. अन्वयितावच्छेदकावच्छिन्नाया एव प्रतियोगितायाः ग्रहणात् पीतघटाभाव प्रत्ययः यत्र नीलघटः न वर्तते तत्र भवत्येव. न तत्र घटत्वम् अन्वयितावच्छेदकं न वा पीतघटत्वं. पीतरूपवान् घटो नास्ति इत्यादौ अन्वयितावच्छेदकं किं भवति? पीतरूपं भवति. नीलघटो नास्ति इदानीं प्रतियोगितावच्छेदकं किम् इति आलोचनीयम्. नीलघटो नास्ति इत्यादौ प्रतियोगितावच्छेदकं घटत्वादिकमेव. कुतः? विशिष्टबोधे विशेष्यवृत्तिधर्मस्यैव प्रतियोगितावच्छेदकत्वम्. अतः नीलघटप्रतियोगिक अभावबोधे प्रतियोगितावच्छेदकं घटत्वं. नीलत्वं किं भवति? अन्वयितावच्छेदकं भवति. विशिष्टबोधे विशेष्यवृत्तिधर्मस्यैव प्रतियोगितावच्छेदकत्वात् नीलघटो नास्ति इत्यत्र नीलविशिष्टघटप्रतियोगिक अभावबोधे विशेष्यवृत्तिधर्मः विशेष्यः घटः तद्वृत्तिधर्मः घटत्वं. तदवच्छिन्ना प्रतियोगिता नीलेत्यादि विशेषणबलात् नीलघटनिष्ठा. अत्र शङ्का क्रियते. नीलघटो नास्ति इत्यादौ नीलादि विशेषणसत्त्वेपि विशिष्टस्य अतिरिक्तत्वात् केवलनिष्ठायाः प्रतियोगितायाः कथं नीलघटादि विशिष्टनिष्ठत्वम् इति आक्षेपः कृतः. तस्य समाधानमुच्यते. विशिष्टञ्च केवलात् न अत्यन्तमतिरिक्तम्. अत एव किमुच्यते नैयायिकैः? विशिष्टं शुद्धात् नातिरिच्यते इति. सर्वदा अतिरिक्तत्वे वैशेषिकानां पदार्थविभागन्यूनतापत्तिः दोषः. एवञ्च विशेषणविशिष्टव्यक्तिनिष्ठत्वात् तदीयप्रतियोगितायाः अन्वयितावच्छेदकावच्छिन्नत्वात् उक्तदोषस्य अवकाशः नास्ति.
एवञ्च अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वम् अभावे व्युत्पत्तिबललभ्यम् इति सिद्धम्। अन्वयितावच्छेदकं घटो नास्ति इत्यत्र घटत्वादिकं, नीलघटो नास्ति इत्यत्र नीलत्वम् अन्वयितावच्छेदकं। प्रतियोगितावच्छेदकं यदि उच्यते तर्हि नीलघटवति पेतघटो नास्ति इति व्यवहारः न भवेत्। तत्र घटत्वं प्रतियोगितावच्छेदकं, ततश्च घटत्वावच्छिन्नाभावस्य बाधितत्वेन तद्व्यवहार अनुपपत्तिः। अतएव रघुनाथ शिरोमणिभिः किमुक्तं? संसर्गाभावः अन्योन्याभावश्च नयर्थः। तत्र च अन्वयितावच्छेदकावच्छिन्न प्रतियोगिताकत्वं व्युत्पत्तिबल लभ्यम् इत्युक्तं शिरोमणिकारैः। प्रतियोगितावच्छेदक इति तत्र नोक्तम्। अत्र शङ्का भवति, घटत्वादेः अवच्छेदकत्वे व्यक्तिविशेषबोधः कथं भवति इति चेत् घटपटादीनां घटत्वादिना शक्तावपि घटमानया इत्युक्तं। तात्पर्यवशात् कासाञ्चिदेव व्यक्तीनां तत्र बोधः भवति। एवं तुल्ययुक्त्या प्रकृते घटत्वमात्रस्यैव अवच्छेदकत्वेपि विशेषणबलात् पेतघटत्वावच्छिन्नैव प्रतियोगिता तत्र पेतघटो नास्ति तत्र प्रतीयते। नयः अत्यन्ताभावार्थकत्वे नीलघटवति अत्र घटो नास्ति इति व्यवहारः न भवति। अत्र घटो नास्ति इति व्यवहारः तत्र न भवति। पीतघटो नास्ति इति व्यवहारः भवत्येव। नयः भेदार्थकत्वे नीलघटः न घटः इति व्यवहारः न भवति। अधर्मशब्दे इव अज्ञानशब्दे नयः विरोधः अर्थः। अर्थात् आरोपितत्वं नया ज्योच्यते, विरोधरूपः अर्थः आर्थः, तद्बोधः मानसिकः पश्चात् भवति। एवञ्च अज्ञानम् इत्यत्र अभावार्थः नय ज्ञानाभावरूप एव अविद्या इति भ्रमः इति कैश्चिदुक्तं निरस्तम्। अविद्येति भ्रमः इति मतं निरस्तं। प्रकृते नयः विरोध्यर्थकत्वेन भावपदार्थ एव अज्ञानशब्दस्य अर्थः। एवञ्च अभावपदेपि विरोध्यर्थकः नै भावविरोधी इत्यर्थः। एवञ्च अभावस्य भावप्रतियोगिकत्वमेव। अतश्च अभावः अभावाभावः इत्यादि व्यवहाराः अप्रामाणिकाः इति मञ्जूषाकारस्य अभिप्रायः। घटाभावो नास्ति तत्र घटाभावकर्तृकसत्ताभावः इति बोधः। येन नाप्राप्ते नैद्वयं ना विष्णुः पृथिवीपतिः नैद्वयस्य प्रकृतार्थ दार्ढ्यं विनैभ्याम् इति सूत्रे भाष्ये उक्तं द्वौ प्रतिषेधौ प्रकृतमर्थं गमयतः न सह सहैव इति। शशशृङ्गं नास्ति तत्र प्रतियोगिनः प्रसिद्धिः नास्ति इत्युक्तौ बौद्धप्रतियोगि प्रसिद्धिः वर्तते, अतः दोषः नास्ति। वह्नित्वेन घटो नास्ति तत्र प्रतियोगिनः प्रसिद्धिः कथम्? अप्रसिद्धप्रतियोगिकायाः अभावबुद्धेः नैयायिकैः स्वीकारात् तत्रापि दोषः नास्ति। वह्नित्वेन घटो नास्ति इत्यादयः ये अभावाः वर्तन्ते ते व्यधिकरणधर्मावच्छिन्न प्रतियोगिताकाः अभावाः। आरोपितत्वं नया ज्योत्स्यते इति मञ्जूषाकाराणां परमसिद्धान्तः। तदेव अत्र विव्रियते। प्रतियोग्यारोपः अभावज्ञाने एवं तद्व्यवहारे च कारणं। प्रतियोग्यनालिङ्गिता भावबुद्धिः न भवति, अतः तस्य अभावेन प्रतियोग्यारोपः अभावज्ञानं प्रति कारणं भवति।
सर्षपे सुमेरुत्वारोपः न संभवति। कुतः? सर्षपः एतावत् परिमाणकः, मेरुः बृहत् परिमाणकः, अतः सर्षपे सुमेरुत्वारोपः न संभवति। एवञ्च यत्र संभवति तत्र प्रतियोग्यारोपः, ततश्च प्रतियोग्यारोपः अभावज्ञाने तद्व्यवहारे च कारणम्। तत्र शङ्का भवति, न एकं प्रियम् इति नैसूत्रस्थभाष्यप्रयोगः। तत्र प्रतियोगी नास्ति, प्रतियोग्यनालिङ्गित अभावबोधः तत्र कथं जायते इति प्रश्नः। प्रतियोग्यारोपः इत्युक्तं किल, तत्र कथम् इति प्रश्नः। प्रतियोग्यनालिङ्गिताभावबोधकस्य न इत्यानुपूर्वीकस्य भाष्यस्य प्रसिद्धिरेव नास्ति। कुतः? नैसूत्रे नैद्वयमिति भवता उच्यते, तत्र नैद्वयं नास्ति, एकः षष्ठ्यन्तः शब्दः, अस्माकम् एकं प्रियं न इत्यर्थः, अतः दोषः नास्ति। एवञ्च आरोपबोधस्य अभावबुद्धौ अहेतुत्वात् इति कौण्डभट्टवचनस्य भवति च एकजातीयानामपि एकस्य प्रतिषेधेन बहूनां सम्प्रत्ययः तद्यथा नन एकं प्रियं नन एकं सुखं नन एकं सुखम् इति नैसूत्रस्थं भाष्यम् अनुकूलं न भवति इति मंजूषाकाराणाम् आशयः। अत्र शङ्का क्रियते आबाधे च इति सूत्रस्थं भाष्यं कथं वर्तते इति परिशीलयामः। तस्य सूत्रस्य को वार्थः? पीडायां द्योत्यायां द्वित्वं विधीयते, एवं बहुव्रीहिवद्भावः विधीयते। तत्र प्रयोगः वर्तते एकं बहुव्रीहिवच्च इति सूत्रे भाष्ये आबाधे च इति सूत्रविहितद्वित्वविषये कः प्रयोगः? न तावन्मात्रं तत्र प्रयुक्तं वर्तते। तत्र प्रतियोग्यनालिङ्गितः अभावबोधः जायते किल, केवलम् अभावः, आरोपः नास्ति, अतः प्रतियोग्यारोपः कारणम् इति कथं वक्तुं शक्यते इति प्रश्नः। समाधानमुच्यते, तत्रापि वाक्ये प्रयोक्तव्ये वाक्यैकदेशप्रयोगः। न जागर्ति इति वाक्ये प्रयोक्तव्ये न इति एकदेशः प्रयुक्तः इति कैयटेन व्याख्यातम्। अतः प्रतियोग्यप्रसिद्धिः अथवा तत्र केवलम् अभावबोधः प्रतियोग्यारोपः नास्ति इति वक्तुं न शक्यते। तादृशदोषः इदानीं परिहृतः। अतः आरोपबोधः अभावबुद्धिं प्रति कारणं न इति भूषणकृत उक्तं वर्तते। तत् वचनं नैसूत्रस्थभाष्य विरुद्धं। न इत्युक्ते सन्देहः स्यात् तस्य पदस्य अर्थः निवर्तते इति ग्रन्थेन नित्यं प्रतियोग्याकाङ्क्षैव दर्शिता। एवञ्च प्रतियोग्यारोपः अभावज्ञानहेतुः। आरोपस्य अभावधीहेतुत्वम् अभिप्रेत्य भाष्ये किमुक्तं? जातिहीने संदेहात् दुरुपदेशाच्च ब्राह्मणशब्दः वर्तते। संदेहात् तावत् कथं? गौरं शुच्याचारं पिङ्गलं कपिलकेशं दृष्ट्वा अध्यवस्यति ब्राह्मणोऽयं ततः पश्चादुपलभते नायं ब्राह्मणः अब्राह्मणोऽयमिति। तत्र संदेहात् ब्राह्मणशब्दः वर्तते। संदेहात् ब्राह्मणशब्दः जातिकृता च अर्धस्य निवृत्तिः दुरुपदेशात् दुरुपदिष्टमस्य भवति अमुष्मिन्नवकाशे ब्राह्मणस्तमानया। एतत् सर्वं भाष्यं। सः तत्र गत्वा यं पश्यति तमध्यवस्यति ब्राह्मणोऽयं ततः पश्चादुपलभते नायं ब्राह्मणः अब्राह्मणोऽयमिति। तत्र दुरुपदेशाच्च ब्राह्मणशब्दः वर्तते।
జాతికృతా చ అర్థస్య నివృత్తిః తదుత్తరం భాష్యే ఉక్తం ఆతశ్చ సందేహాత్ దురుపదేశాద్వా నహ్యయం కాలం మాశరాశివర్ణం ఆపనే ఆసీనం దృష్ట్వా అధ్యవస్యతి బ్రాహ్మణోయమితి నిర్జ్ఞాతం తస్య భవతి ఇది భాష్యం. తస్య కోవాభిప్రాయః బ్రాహ్మణదృష్ట గౌరత్వాది గుణదర్శనాత్ బ్రాహ్మణ భిన్నే అథవా దుష్టోపదేశాద్వా అబ్రాహ్మణే పూర్వం బ్రాహ్మణోయం ఇది అధ్యవస్యతి తతః పశ్చాత్ ఉపలభతే నాయం బ్రాహ్మణః ఇతి తతః అబ్రాహ్మణః ఇతి ప్రయోగం కరోతి. ఆదౌ సందేహాత్ అథవా దురుపదేశాద్వా అబ్రాహ్మణే బ్రాహ్మణత్వాధ్యవసాయః తదుత్తరం అయం అబ్రాహ్మణః ఇతి తస్య ప్రత్యయః. యస్య యత్ర వస్తు తత్వం నిర్జ్ఞాతం భవతి తత్ర ఆరోపః నాస్తి, అతః తత్ర తదభావజ్ఞానం నాస్తి, అతః బ్రాహ్మణ శబ్ద ప్రయోగः నాస్తి, అబ్రాహ్మణ శబ్ద ప్రయోగోపి నాస్తి ఇది అస్య భాష్యస్య ఆశయः. ఏవంచ అనేన భాష్యేన కిం లబ్ధం ప్రతియోగ్యారోపः అభావజ్ఞానం ప్రతి కారణం. కుతః అన్వయ వ్యతిరేకాభ్యాం తత్సత్వే తత్సత్వం తదభావే తదభావః ఇది అన్వయ వ్యతిరేకాభ్యాం ప్రతియోగ్యారోపः అభావజ్ఞానం ప్రతి హేతుః ఇది సిద్ధం. ఆరోపస్య అభావధీ హేతుత్వం అభిప్రేత్య ఆరోపిత రజితత్వాయామేవ శుక్తౌ నేదం రజతం ఇది ప్రతీతిః ఇది లీలావత్యాం ఉక్తం. అతయేవ ప్రతియోగ్యధికరణాభ్యాం అభావో నిరూప్యతే ఇది వృద్ధైః ఉక్తం వర్తతే. అధికరణం ఇత్యుక్తౌ ప్రతియోగ్యారోపాధికరణం తదేవ అభావాధికరణం. ఏవంచ ఆరోపస్యైవ శబ్దప్రయోగ కారణత్వాత్ బోద్ధురపి ప్రతియోగ్యారోపిత విషయస్యైవ ప్రతీత్యా ఆరోపితత్వమేవ నయర్థః నామ నయాద్యోచ్యతే నతు అభావః. అత్ర బ్రాహ్మణో నాస్తి ఇత్యాదావపి ఏతద్దేశాధికరణిక ఆరోపిత బ్రాహ్మణ కర్తృక సత్తా ఇది బోధః. పూర్వోక్తరీత్యా బ్రాహ్మణ కర్తృక సత్తా భావః ఏవం రీత్యా బోధః న సచ బోధః ఆర్థః అభావ విశేష్యక బోధః. అసమస్తస్థలే నయః క్రియాయాం అన్వయాత్ సత్తాయా ఏవ ఆరోపితత్వం సత్తాభావ బోధస్తావత్ ఆర్థః. న ఏకం అనేకం ఆరోపిత ఏకత్వవత్ ఏవం రీత్యా తత్ర బోధః జాయతే. అనేకం ఇత్యుక్తౌ ద్విబహూనాం సంప్రత్యయః కథం ఇతి ప్రశ్నే ప్రసజ్యాయం క్రియాగుణౌ తతః పశ్చాత్ నివృత్తిం కరోతి తద్యథా ఆశయ శాయయ భోజయ అనేకం ఇది సమాహితం. తత్ర అనేకః జనః ఆగతః ఇత్యాదౌ బహూనాం సంప్రత్యయః కథం ఇది ఏకదేశినా శంకా కృత. తాం శంకాం అభ్యుపేత్య కథం సమాహితం ఇత్యుక్తౌ ప్రసజ్యాయం క్రియాగుణౌ ఇది సమాహితం భాష్యే. పర్యుదాసపక్షే బహూనాం ప్రతీతిః భవతి తద్భిన్నః ఇతి. తత్ర ద్విత్ర్యాదినిర్ణయః తాత్పర్యవశాత్ ఆరోపిత ఏకత్వవత్వేనైవ బోధాత్ ఏకవచన సిద్ధిః ఇది ఉద్యోతకృత స్పష్టీకృతం. అసమస్తస్థలే పర్యుదాసే అథవా ప్రసజ్య ప్రతిషేధే వా సర్వత్ర ఆరోపితత్వమేవ నయర్థః. అయం నాగేశస్య సిద్ధాంతః. అనేకం తత్ర ఆరోపిత ఏకత్వవత్వేన బోధాత్ ఏకవచన సిద్ధిః. పర్యుదాసే
द्व्यादि संख्यायुक्त एव अनेक शब्दस्य अर्थः। यस्मात् द्व्यादिषु एकत्वम् आरोप्य प्रतिषेध्यते, यथा अब्राह्मणे क्षत्रियादौ ब्राह्मणत्वम् आरोप्य प्रतिषेध्यते, तद्वत् अनेकशब्देन संख्यान्तरयुक्तः उच्यते। द्वित्र्यादिप्रतीतिः द्वौ बहवः इति प्रतीतिः तात्पर्यवशात्। एवञ्च अनेकम् आरोपित एकत्ववत्। एवं रीत्या पर्युदासस्थले वा प्रसज्यप्रतिषेधस्थले वा सर्वत्र आरोपितत्वमेव नयर्थः, अत्यन्ताभावः नयर्थः, भेदः नयर्थः इति दर्शनान्तरीयं यन्मतं वर्तते तत्तु न युक्तम् इति मञ्जूषाकाराणाम् आशयः इति शम्।